षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमतत्रिशूलमभयं खेटं धनुस्वस्तिकं पाशं कुक्कुटमङ्कुशं च वरदं दोर्भिर्दधानं सदा ध्याये दीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितं सुब्रह्मण्यं प्रणम्यहं सर्वज्ञं सर्वगं सदा अभीष्टफलसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानदाता च द्वितीयो स्कन्द एव च अग्निर्गर्भस्तृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयस्तु कुमाराश्चष्टमास्तथा नवमः षण्मुखश्चोक्तो दशमस्तारकान्तकः एकादशश्च सेनानीर्गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडशः शिखिवाहनः एवं षोडश नामानि जपेत् सन्ध्यासु नारद बृहस्पति समो वाग्मी ब्रह्मतेजा भवेद्ध्रुवम् कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति स्कन्दस्यैव प्रसादितः यद्यत् प्रार्थयन्ते मर्त्यास्ते तत्तत् सर्वार्थमाप्नुयात् सुब्रह्मण्य नमस्तुभ्यं सुरसेनाग्रगामिने ईश्वरप्रियपुत्राय शूरतारकशत्रवे इति सम्प्रार्थ्य देवेशं सर्वाभीष्टप्रदं नृणां जपेत् षोडशनामानि शुचिर्भूत्वा निरन्तरम् इति श्री सुब्रह्मण्य षोडशनामस्तोत्रं सम्पूर्णम्।